ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇದು ಅತ್ಯಂತ ಪವಿತ್ರ ಮತ್ತು ಪುಣ್ಯ ದಿನ. ಈ ದಿನಕ್ಕೋಸ್ಕರ ಎಲ್ಲಾ ದೇವರು ಕಾಯುತ್ತಿದ್ದರು. ಈ ದಿನದಂದೇ ಶಿವದೇವರು ತಮ್ಮ ತಪಸ್ಸಿನಿಂದ ಹೊರಬಂದಿದ್ದರು. ಈ ದಿನ ಬೇರೆ ಯಾವುದೂ ಅಲ್ಲ, ಭಗವದ್ಗೀತೆಯ ಜಯಂತಿಯ ದಿನ. ಈ ದಿನದಂದೇ ಕುರುಕ್ಷೇತ್ರದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಮಹಾನ್ ಯೋಧ ಶ್ರೀ ಅರ್ಜುನರಿಗೆ ಗೀತೋಪದೇಶವನ್ನು ಕೊಟ್ಟದ್ದು. ಈ ದಿನ ನಾನು ಶ್ರೀಕೃಷ್ಣ ದೇವರ ಒಂದು ಅತ್ಯಂತ ಅಪರೂಪದ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇನೆ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಬ್ರಹ್ಮವೈವರ್ತ ಮಹಾಪುರಾಣದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಸ್ವತಃ ಬ್ರಹ್ಮದೇವರೇ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಮತ್ತು ಸಂಜೆ ಭಕ್ತಿಯಿಂದ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ 1000 ಜನ್ಮಗಳಿಗಾಗುವಷ್ಟು ಪುಣ್ಯ ಫಲ ದೊರೆಯುತ್ತದೆ. ಬದುಕಿನುದ್ದಕ್ಕೂ ಶ್ರೀಕೃಷ್ಣ ದೇವರ ಅಸೀಮಿತ ಆಶೀರ್ವಾದ ದೊರೆಯುತ್ತದೆ. ಕೆಟ್ಟ ಕನಸು ಬರುವುದಿಲ್ಲ. ಕಷ್ಟಗಳೆಲ್ಲ ದೂರವಾಗುತ್ತವೆ. ಮನಸ್ಸು ಶಾಂತವಾಗುತ್ತದೆ. ಅಪಾರ ಧನ ಲಾಭವಾಗುತ್ತದೆ. ಪಾಪಕರ್ಮಗಳೆಲ್ಲ ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಸಕಲ ಸಾಂಸಾರಿಕ ಸುಖ ದೊರೆಯುತ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಭಗವದ್ಗೀತೆಯ ಬಗ್ಗೆ, ಭಗವದ್ಗೀತೆಯಲ್ಲೇ ಇರುವ ಒಂದು ಸುಂದರವಾದ ಅರ್ಥವನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ. ಭಗವದ್ಗೀತೆಯ ಮೊದಲನೇ ಅಧ್ಯಾಯದಲ್ಲಿರುವ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ: ಎಲ್ಲ ಉಪನಿಷತ್ತುಗಳು ಆಕಳುಗಳು, ಕೃಷ್ಣನು ಹಾಲು ಕರೆಯುವವನು, ಅರ್ಜುನನು ಕರು, ಮಹದ್ಗೀತಾಮೃತವೇ ಹಾಲು ಮತ್ತು ಜ್ಞಾನಿಗಳು ಅದನ್ನು ಕುಡಿಯುವವರು ಎಂದು. ಹಾಗಾಗಿ ಇವತ್ತಿನಿಂದ ನಾವೆಲ್ಲ ಭಕ್ತರು ಸ್ವಲ್ಪ ಸ್ವಲ್ಪ ಭಗವದ್ಗೀತೆ ಅನ್ನುವ ಅಮೃತ ಸಮಾನ ಹಾಲನ್ನು ಕುಡಿಯೋಣ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇಂದ್ರದೇವರ ಮೈಯಲ್ಲಿ ಎಷ್ಟು ಕಣ್ಣುಗಳಿವೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ 1000. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸುನೀತಾಜಿ. ಸುನೀತಾಜಿ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಭಗವದ್ಗೀತೆ ಜಯಂತಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು? ಎ ಗೀತಾ ಜಯಂತಿ, ಬಿ ಸೀತಾ ಜಯಂತಿ, ಸಿ ರಾಧೆ ಜಯಂತಿ, ಡಿ ರುಕ್ಮಿಣಿ ಜಯಂತಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಭಗವದ್ಗೀತೆ ಜಯಂತಿ ವಿಶೇಷ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳ್ವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಕೃಷ್ಣಾಯ ನಮಃ, ಓಂ ಶ್ರೀ ಭಗವದ್ಗೀತಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಕರ್ಪೂರವನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಕರ್ಪೂರವನ್ನು ಖರೀದಿಸಬಹುದು. ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ನ ಕರ್ಮಕ್ಷೇತ್ರಮೇವೇದಂ ಬ್ರಹ್ಮಲೋಕೋऽಯಮೀಪ್ಸಿತಃ ತಥಾಪಿ ನ ಸ್ಪೃಹಾ ಕಾಮೇ ತ್ವದ್ಭಕ್ತಿ ವ್ಯವಧಾಯಕೆ ತ್ವಂ ಮಹೇಶ ಮಹಾಜ್ಞಾತಾ ದುಸ್ವಪ್ನಂ ಮಾಂ ನ ದರ್ಶಯ. ನ ಕರ್ಮಕ್ಷೇತ್ರಮೇವೇದಂ ಬ್ರಹ್ಮಲೋಕೋऽಯಮೀಪ್ಸಿತಃ ತಥಾಪಿ ನ ಸ್ಪೃಹಾ ಕಾಮೇ ತ್ವದ್ಭಕ್ತಿ ವ್ಯವಧಾಯಕೆ ತ್ವಂ ಮಹೇಶ ಮಹಾಜ್ಞಾತಾ ದುಸ್ವಪ್ನಂ ಮಾಂ ನ ದರ್ಶಯ. ನ ಕರ್ಮಕ್ಷೇತ್ರಮೇವೇದಂ ಬ್ರಹ್ಮಲೋಕೋऽಯಮೀಪ್ಸಿತಃ ತಥಾಪಿ ನ ಸ್ಪೃಹಾ ಕಾಮೇ ತ್ವದ್ಭಕ್ತಿ ವ್ಯವಧಾಯಕೆ ತ್ವಂ ಮಹೇಶ ಮಹಾಜ್ಞಾತಾ ದುಸ್ವಪ್ನಂ ಮಾಂ ನ ದರ್ಶಯ. ನ ಕರ್ಮಕ್ಷೇತ್ರಮೇವೇದಂ ಬ್ರಹ್ಮಲೋಕೋऽಯಮೀಪ್ಸಿತಃ ತಥಾಪಿ ನ ಸ್ಪೃಹಾ ಕಾಮೇ ತ್ವದ್ಭಕ್ತಿ ವ್ಯವಧಾಯಕೆ ತ್ವಂ ಮಹೇಶ ಮಹಾಜ್ಞಾತಾ ದುಸ್ವಪ್ನಂ ಮಾಂ ನ ದರ್ಶಯ. ನ. न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः तथापि न स्पृहा कामे त्वद्भक्तिव्यवधायके त्वं महेश महाज्ञाता दुःस्वप्नं मां न दर्शय।